यावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि एष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्ध प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः पितरो वसवः साध्यः यश्विनो मरुतो मनुः वायुर्वह्ने प्रजा प्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्य खगपूषा गभस्तिमान् सुवर्ण सदृशो भानुः हिरण्यरेता दिवाकरः हरिदश्वसहस्राक्षी सप्तः सप्तिमरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भस्य शिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः सिंहस्य शिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिर्ये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नम पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय चित्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वर्णये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नासयत्येष वैभूतं तथैव सृजति प्रभुः आयत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एवमापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम चैथा यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तथा धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराजम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अधरविरवदन्निरीक्ष रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संक्षयं विदित्वा सुरगणमध्ये गतो वचस्वरेति हरिः ओम हरिः ओम हरिः ओम। इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदि काव्ये युद्धकाण्डे सप्तोत्तरशततमः सर्गः सम्पूर्णम्। हरिः ओम हरिः ओम हरिः ओम। జై శ్రీరామ్ జై హనుమమ్మ. 3 సార్లు చదవాలి అని గురుగారు ఆదేశించారు, అందుకు అలాగ నేను అంత ఫాస్ట్ గా చదివాను. జై శ్రీరామ్ జై హనుమమ్మ. అది మనకి అంటే ఇది లోకా సమస్త సుఖినో భవంతు అని మనం మొదలు పెట్టాము. సో అందుకు అందరికి ఆయురారోగ్యాలు అష్టైశ్వర్యాలు ఇవ్వాలి. ఆ సీతారామచంద్ర స్వామి, ఆ సూర్యాంతర్వర్తి అయిన ఆ రామచంద్ర స్వామి మనందరినీ కాపాడాలని కోరుకుంటున్నాను. జై శ్రీరామ్ జై శ్రీరామమ్మ. అమ్మ పద్మ గారు ఒక్క మాట, ఈ 29వ